नमस्कारः। पूर्वतनपाठे परिचये वयं स्वरसन्धिं पठितवन्तः। इदानीं वयं शिक्षापाठ्यक्रमे व्यञ्जनसन्धिं पठिष्यामः। व्यञ्जनसन्धिः सन्दर्भे एतत् आवश्यकमस्ति यद् व्यञ्जनवर्णैः सह यदि स्वरवर्णः अथवा व्यञ्जनवर्णः एतेषां यदि योगः भवति अथवा पश्चात् एते वर्णाः भवन्ति तर्हि व्यञ्जनसन्धिः इति उच्यते। एतस्मिन् पाठे वयं व्यञ्जनसन्धिं ज्ञास्यामः। व्यञ्जनसन्धेः अनेके प्रकाराः भवन्ति। तत्र वयम् आरम्भे श्चुत्वसन्धिं ज्ञास्यामः। यथा अत्र अस्ति श्चुत्वसन्धिः। यथा रसगोलके मधुरत्वम् अस्ति। रसगोलके मधुरत्वम् अस्ति नाम मधुरनामकः गुणः अस्ति। तथा अस्मिन् सन्धौ श्चुत्वं भवति। इत्युक्ते अत्र आरम्भे श्चुत्व इत्यत्र षकारः अस्ति, चवर्गः अस्ति। इत्युक्ते षकारः, चवर्गः इत्युक्ते च, छ, ज, झ, ञ। श्चुत्व भवति। एतस्मिन् सन्धौ यदा परिणामः भवति, परिवर्तनं भवति, तदा श्चुत्वं भवति। इत्युक्ते षकारः च, छ, ज, झ, ञ इत्येते वर्णाः भवन्ति। यथा वयं पूर्वं स्वरसन्धौ ज्ञातवन्तः यत् पूर्ववर्णाः भवन्ति, परवर्णाः भवन्ति। पूर्ववर्णे अपि स्वरः भवति, परवर्णे अपि स्वरः भवति। तदनन्तरम् आदेशः भवति। तथा अत्र व्यञ्जनसन्धौ पूर्ववर्णः भवति, परवर्णः भवति। किन्तु अत्र व्यञ्जनसन्धौ विशेषः इत्युक्ते आरम्भे व्यञ्जनं भवेत्, तदनन्तरं स्वरः भवेत् अथवा व्यञ्जनानि भवेयुः। उभयथा अपि भवितुमर्हति। तदा परिणामः तु व्यञ्जनसन्धिरूपेण भवति। एतादृशस्य सन्धेः नाम व्यञ्जनसन्धिः भवति। अत्र वयं पश्यामः पूर्वं हरिस् सेते इति अस्ति। अत्र हरिः इति शब्दः अस्ति। अत्र विसर्गः अस्ति। एषः विषयः विसर्गसन्धेः विषयः अस्ति। अग्रे वयं विस्तरेण ज्ञास्यामः। किन्तु अत्र विसर्गः यः अस्ति, विसर्गस्य स्थाने अत्र सकारः अस्ति। इदानीं व्यञ्जनसन्धिनिमित्तम् अत्र वयम् इतः अग्रे गच्छामः। हरिस् शेते अत्र सकारः अस्ति, अत्र षकारः अस्ति। पूर्ववर्णे यदि सकारः अस्ति, अनन्तरं यदि परवर्णे षकारः अस्ति, इत्युक्ते एतस्य सकारस्य एतेन सकारेण सह योगः अस्ति, सम्बन्धः अस्ति। योगः इति अत्र विशेषः शब्दः अस्ति। योगः इत्युक्ते सम्बन्धः। एषः सम्बन्धः अनन्तरवर्णे अपि भवितुमर्हति, पूर्ववर्णे अपि भवितुमर्हति। इत्युक्ते एषः वर्णः अत्रापि भवितुमर्हति, एषः वर्णः अत्रापि भवितुमर्हति। किन्तु परिवर्तनं तु एतस्य वर्णस्य स्थाने भवति, सकारस्य स्थाने भवति। अतः अत्र परिवर्तनं भवति। षकारः इत्युक्ते एषः सकारः भवति। यथा पूर्वम् उक्तं श्चुत्वं भवति, तथा एषः षकारः भवति। अतः तस्य उदाहरणरूपेण हरिस् सेते, हरिष्येते एषः षकारः
परिवर्तितः रूपः भवति। अग्रे वयं गच्छामः। लक्ष्मणः इति शब्दः अस्ति। यथा हरिः विसर्गः अस्ति तथा अत्र लक्ष्मणः तस्य पुनः सकारः लक्ष्मणश्चञ्चलम्। अत्र एतस्य सकारस्य अनन्तरम् अत्र चवर्गस्य चकारः अस्ति, अतः एतस्य सकारस्य स्थाने एषः शकारः भवति। लक्ष्मणश्चञ्चलम् एषः सकारः भवति। इदानीं शकारस्य अनन्तरं यदि शकारः अथवा चवर्गस्य कोऽपि वर्णः भवति चेत् वयं कः परिणामः भवति इति वयं दृष्टवन्तः। तथा अत्र यदि शकारस्य स्थाने तु इति अस्ति, तु इत्युक्ते तवर्गः, इत्युक्ते तवर्गस्य यः कोऽपि वर्णः त थ द ध न एतेषु यः कोऽपि वर्णः यदि भवति तेन सह यदि शकारस्य अथवा चवर्गवर्णानां यः कोऽपि वर्णः चवर्गवर्णेषु यः कोऽपि वर्णः भवति तर्हि तत्रापि उश्चुत्वं भवति। यथा अत्र अग्रिमम् उदाहरणमस्ति मृत् शकटिका। अत्र इदानीं तवर्गः अस्ति, तवर्गेन सह अत्र शकारस्य योगः अस्ति, अतः अत्र तवर्गस्य स्थाने चवर्गः भवति। अत्र कश्चन अंशः अवधातव्यः। यथा तवर्गः यथा अस्ति त थ द ध न, तथा एतेषां वर्णानां स्थाने यदा परिवर्तनं भवति तदा क्रमशः परिवर्तनं भवति। यथा त थ द ध न अस्ति तथा क्रमशः त स्थाने च, थ स्थाने छ, द स्थाने ज, ध स्थाने छ, न स्थाने य इति एवं क्रमेण एव परिवर्तनं भवति। तथा अग्रिमम् उदाहरणं पश्यामः चेत् मरुत् इति तकारः अस्ति, तकारेण सह च वर्णस्य संयोगः अस्ति, योगः अस्ति, अतः तकारस्य स्थाने चकारः इति परिवर्तनं भवति। तथा मरुत् चलति, मरुत् चलति। यथा योगशब्दविषये वयं चिन्तितवन्तः। योगः पूर्ववर्णः यदि चवर्गः भवति, नाम शकार अथवा चवर्गः पूर्ववर्णे अपि भवितुमर्हति, शकारः अथवा तवर्गः परवर्णे अपि भवति। अग्रिमे उदाहरणे तथा अस्ति। यज् इति अस्ति, एषः चवर्गस्य वर्णः जकारः अस्ति। एषः जकारः पूर्वमस्ति, एतस्य जकारस्य न इति तवर्गवर्णस्य नकारेण संयोगः अस्ति, अतः अत्र परिवर्तनम् एतस्य स्थाने भवति। परिवर्तनं तु सर्वदा एतस्य स्थाने भवति, सकारस्य स्थाने अथवा त वर्गस्य यः वर्णः भवति तस्य स्थाने भवति। अतः अत्र नकारस्य स्थाने परिवर्तनं भवति, क्रमशः परिवर्तनं भवति, क्रमानुगुणं परिवर्तनं भवति इति कारणेन अत्र ञकारः अस्ति। अतः अत्र एवं भवति यज्ञः। अत्र ञः इत्यत्र ज ञ अः इति, अतः अत्र नकारस्य स्थाने यकारः इति परिवर्तनम् अस्ति। एवं परिवर्तनं भवति। तथा एतस्य वयं दृष्टवन्तः। हरिष्येते, हरिष्येते, लक्ष्मणश्चञ्चलं, लक्ष्मणश्चञ्चलं, मृत् शकटिका, मृच् शकटिका, मरुत् चलति, मरुत् चलति, यज् नः, यज्ञः। अत्र अन्यः एकः प्रश्नः मनसि उदेति। यथा अत्र शकारस्य अथवा च वर्गस्य
यस्य कस्यापि वर्णस्य योगः यथा एतस्य उदाहरणे अस्ति, तथा यदि अत्र शकारस्य योगः भवति, यथा अत्र अस्ति प्रश् इति अस्ति, अत्र प्रश् इत्यत्र शकारः अस्ति, अत्र योगः अस्ति, शकारस्य, शकारः इदानीम् आरम्भे अस्ति, तेन सह न वर्णस्य योगः अस्ति। अत्र तर्हि एतस्य नियमानुसारं, श्चुत् सन्धेः नियमानुसारम् अत्र परिवर्तनं भवेत्, तथा अत्र परिवर्तनं नास्ति। एषः अपवादः अस्ति प्रश्नः इति। अत्र श्चुत् सन्धेः नियमः अत्र न परिवर्तते, अतः अत्र सन्धिः न भवति। इदानीं वयं शिक्षापुस्तके विद्यमानानि उदाहरणानि पठामः, अवगच्छामश्च। श्चुत्वसन्धिः पुस्तकस्थानि उदाहरणानि पठामः। वैकुण्ठे शेषतल्पे हरिष्येते। वैकुण्ठः अस्ति, तत्र शेषतल्पः भवति, शेषनागः यः अस्ति तस्य तल्पः, तत्र हरिः शेते, हरिष्येते। रामः लक्ष्मणश्च अरण्यं गतौ। सायंकाले मन्दं मरुच्चलति। आकाशे शरच्चन्द्रः प्रकाशते। संजीवनी मृतम् उज्जीवयति। बालः मृच्छकटिकां रचितवान्। तज्ज्ञात्वा पठ। कश्चन भिक्षुकः आगतः। भवान् यद् वदति तच्चिन्त्यम्। कियच्चिरं प्रतीक्षणीयं मया? अत्र वयं जानीमः, स्थूलाक्षरैः यानि पदानि लिखितानि सन्ति तत्र व्यञ्जनसन्धिः अस्ति, अपि च अत्र श्चुत्वसन्धेः उदाहरणम् अस्ति। एकवारं वयं स्थूलाक्षरैः लिखितानि उदाहरणानि पुनः पठामः, सन्धिविच्छेदमपि कुर्मः। हरिष्येते, हरिस्सेते। सकारस्य स्थाने शकारः जातः। लक्ष्मणश्च, लक्ष्मणश्च, अत्रापि सकारस्य स्थाने शकारः जातः। मरुच्चलति, मरुत् चलति, अत्र तकारस्य स्थाने चकारः जातः। शरच्चन्द्रः, शरत् चन्द्रः, अत्रापि तकारस्य स्थाने चकारः जातः। उज्जीवयति, उत् जीवयति, अत्र तकारस्य स्थाने आरम्भे चकारः भवति, अनन्तरं जकारः भवति। मृच्छकटिका, मृच्छकटिका, अत्र तकारस्य स्थाने चकारः जातः। तज्ज्ञात्वा, तत् ज्ञात्वा, अत्र तकारस्य स्थाने जकारः जातः। अत्रापि तकारस्य स्थाने दकारः भवति, अनन्तरं जकारः भवति। कश्चन, कश्चन, अत्र सकारस्य स्थाने शकारः जातः। तत् चिन्त्यं, तच्चिन्त्यं, तत् चिन्त्यं, तकारस्य स्थाने चकारः। कियच्चिरं, कियत् चिरं, तकारस्य स्थाने चकारः। एवं नियमः एवमस्ति यद् पूर्वं यदि सकारः अथवा तकारः इत्येतेषु कश्चन वर्णः भवति, तदनन्तरं यदि शकारः अथवा चवर्गः इत्येतेषु
कस्यापि वर्णस्य यदि योगः भवति तर्हि सकारस्य स्थाने शकारः अथवा तवर्गवर्णानां स्थाने क्रमशः चवर्गवर्णाः भवन्ति। अत्र पुस्तके तालिका अपि अस्ति, वयं तालिकां दृष्ट्वा सम्यक् तत्र अवगच्छामः। अभ्यासः, अत्र प्रथमः अभ्यासः, द्वितीय अभ्यासः अस्ति। प्रथमे अभ्यासे अत्र अस्माभिः सन्धिः करणीयः अस्ति। यथा प्रथमम् उदाहरणम् अस्ति शिशुस्सेते, शिशुस्सेते। अत्र सकारस्य स्थाने शकारः इति तालव्यशकारः परिवर्तितं रूपं भविष्यति। एवमेव अन्येषु उदाहरणेषु वयम् अभ्यासं कृत्वा लिखामः, अनन्तरम् एतस्य पाठस्य अन्ते यत्र उत्तरं दत्तमस्ति ततः मेलयित्वा पश्यामः यद् वयं लिखितवन्तः तद् सम्यक् अथवा असम्यक् इति वयम् आत्मनः परीक्षणमपि कर्तुं शक्नुमः। एवमेव द्वितीय उदाहरणे अस्माभिः परीक्षणं करणीयम्, आत्मनः परीक्षणं करणीयम्। कथमस्ति इत्युक्ते अत्र यथा विष्णुश्चालयति, आरम्भे वयं सन्धिविच्छेदं कुर्मः, विष्णुः चालयति। सन्धिविच्छेदानन्तरं कः कः वर्णः, पूर्वं यथा अत्र विष्णुस् सकारः अस्ति, तदनन्तरं चकारः अस्ति, चालयति इत्यत्र यः चकारः अस्ति सः चकारः, अत्र सकारस्य स्थाने श-वर्णः इति परिवर्तितः वर्णः भवति। एवं वयं प्रति उदाहरणे पूर्वं कः वर्णः, तेन सह पुनः कस्य वर्णस्य संयोगः, तदनन्तरं कस्य स्थाने कस्य वर्णस्य परिवर्तनं जातम् इत्यपि वयम् आत्मनः परीक्षणं कुर्मः। तदनन्तरं वयम् उत्तरतः वयं स्वस्य मेलनमपि करिष्यामः। तर्हि श्चुत्वसन्धेः सन्दर्भे वयम् एवं ज्ञातवन्तः, यदि आरम्भे सकारः अस्ति तेन सह यदि शकारस्य अथवा चवर्गस्थ कस्यापि वर्णस्य योगः अस्ति तर्हि सकारस्य स्थाने शकारः भवति। द्वितीया स्थितिः एवम् अस्ति, यदि तवर्गः अस्ति तदनन्तरं यदि तस्य शकारस्य अथवा चवर्गस्थवर्णस्य कस्यापि योगः अस्ति तर्हि तवर्गस्य स्थाने चवर्गः भवति। एवमेव तृतीया स्थितिः एवम् अस्ति, यदि चवर्गः अस्ति, चवर्गस्थः कश्चित् वर्णः अस्ति, तदनन्तरं तवर्गस्थ कश्चित् वर्णः अस्ति, तर्हि तत्र तवर्गस्य स्थाने चवर्गः भवति। यदा कदापि परिवर्तनं भवति सकारस्य स्थाने अथवा तवर्गस्य स्थाने भवति। पश्यन्तु, तवर्गस्य स्थाने एव भवति, शकारः भवति अथवा चवर्गः भवति इति संक्षेपेण वयं स्मरामः चेत् सम्यक् भवति। चतुर्थी स्थितिः या अस्ति, आरम्भे यदि शकारः अस्ति तदनन्तरं यदि तवर्गस्य योगः अस्ति तर्हि सा स्थितिः, तत्र परिवर्तनं, तस्यां स्थितौ परिवर्तनं न भवति इति स्मर्तव्यम्। अपवादः भवति। वयं पूर्वं दृष्टवन्तः आस्म, प्रश्नः इत्यत्र सन्धिः श्चुत्वसन्धिः न भवति। यदि श्चुत्वसन्धिम् अवगच्छामः तर्हि ष्टुत्वसन्धिमपि तथैव अवगन्तुं शक्नुमः। अत्र पूर्ववर्णः तु तथैव भवति, सकारः भवति अथवा तवर्गस्थः कश्चित् वर्णः भवति। तेन सह यदि शकारस्य अथवा तवर्गस्थवर्णस्य संयोगः भवति तर्हि ष्टुत्वं भवति। ष्टुत्वं भवति इत्युक्ते शकारः भवति अथवा ट अथवा ठ अथवा ड अथवा ढ अथवा न इत्येतेषु कश्चित् वर्णः भवति। अतः अत्र एतस्य एव नाम अस्ति ष्टुत्वं। शकारत्वम् आयाति अथवा
टुत्वम् आयाति। एतस्य सर्वस्य नाम भवति संक्षेपेण टुत्वम् इति। ट ठ ड ढ न इत्येतेषु कश्चित् वर्णः भवति। अत्र वयम् उदाहरणे वयं पश्यामः। अत्र यथा धनुः इति शब्दः अस्ति, अत्र विसर्गः अस्ति, विसर्गस्य स्थाने सकारः, धनुस् इति अस्ति। टङ्कारः, अत्र पश्यन्तु सकारः अस्ति, सकारस्य टवर्गस्थ टकारेण सह योगः अस्ति, सम्बन्धः अस्ति, अतः सकारस्य स्थाने शकारः इति भवति। तथैव तदा उदाहरणं भवति धनुष् टङ्कारः। अत्र पश्यन्तु एतस्य सकारस्य स्थाने शकारः अस्ति, एषः एव शकारः अत्र अस्ति। अत्र एवं धनुष्टङ्कारः इति रूपं भवति। बृहत् इति तवर्गस्थतकारः अस्ति, तवर्गस्थः तकारः, तदनन्तरं तस्य योगः टवर्गस्थटकारेण सह अस्ति, अतः तकारस्य स्थाने अत्र टकारः इति भवति। बृहत् टीका इति यदा भवति बृहत् टीका, अत्र त इति पूर्वम् आसीत्, तस्य स्थाने टकारः इति भवति, बृहत् टीका। यदि योगः अस्ति इति कारणेन एषः यः अस्ति ष्टुत्वम्, अत्र एतस्य योगः अत्रापि भवितुमर्हति। उदाहरणार्थम् आकृष् इत्यत्र शकारः अस्ति इत्युक्ते ष्टुना नाम एषः शकारः, एतस्य योगः अस्ति। इदानीं तवर्गस्थतकारः अत्र अस्ति, अनन्तरम् अस्ति, अतः एतादृशस्थितौ अपि तवर्गस्य स्थाने एव परिवर्तनं भवति, टकारः भवति, तकारस्य स्थाने टकारः इति भवति। अत्र आकृष्टः आकृष्टः, अत्र त स्थाने ट इति जातम्। तथा षन् नगर्यः इति स्थितिः अस्ति। एतत् षन् षट् इति अर्थे अस्ति, नगर्यः। अत्र इदानीं तवर्गस्थनकारः अस्ति, एतेन सह संयोगः अस्ति इति कारणेन अत्र इदानीं तवर्गस्थनकारस्य स्थाने टवर्गस्थनकारः इति परिवर्तनं भवति। तदा भवति षन्नगर्यः। इदानीम् अत्र एषः नकारः न परिवर्तितः, तवर्गस्थनकारः परिवर्तितः, तत्र टवर्गस्थः नकारः जातः इति एवं रूपं भवति षन्नगर्यः। तर्हि अत्र चतुर्धा स्थितिः भवति। एवं सकारस्य अथवा तवर्गस्य यदि शकारेण सह अथवा टकारेण सह योगः भवति तर्हि सकारस्य स्थाने शकारः भवति, तवर्गस्य स्थाने टवर्गः भवति। अत्र तवर्गस्थः कश्चित् वर्णः भवितुं शक्नोति, तर्हि तस्य स्थाने क्रमशः तदनुगुणम् एव टवर्गस्थः कश्चित् वर्णः भवति। एवं अत्र यदि शकारः अथवा टवर्गः यदि आरम्भे भवति तदनन्तरं तवर्गस्य योगः भवति तर्हि तवर्गस्य स्थाने टवर्गः इति भवति। एवं रूपं सम्भवति। एतत् ष्टुत्वसन्धेः अयं नियमः अस्ति। इदानीं पुस्तकस्थानि उदाहरणानि वयं पठामः। ष्टुत्वसन्धेः विषये वयम् इतोपि अभ्यासं कुर्मः। अत्र ष्टुत्वसन्धेः उदाहरणानि सन्ति। मल्लिनाथेन कुमारसम्भवस्य बृहत् टीका लिखिता। टीका संस्कृतग्रन्थानां यदा कोऽपि विस्तरेण तस्य विश्लेषणं करोति तदा तस्य कृते टीका इति उच्यते। अतः अत्र मल्लिनाथेन कुमारसम्भवस्य बृहत् टीका लिखिता, बृहत् विस्तृतविवेचनं कृतमस्ति। सः उट्टङ्कनं करोति। उट्टङ्कनं नाम
यथा सङ्गणक इत्यादिषु वयं टङ्कनं कुर्मः, तस्य नाम अस्ति उट्टङ्कनम्। पतङ्गः आकाशे उड्डयते। पतङ्ग शब्दं वयं जानीमः एव, आकाशे उड्डयते, डयनं करोति। रामेण धनुष्टङ्कारः कृतः। धनुषः या रज्जुः भवति तत् आकृष्य यदि त्यज्यते, त्यागः भवति, तदा तत्र टङ्कारः इति ध्वनिः भवति, अतः तस्य नाम भवति धनुष्टङ्कारः। कन्याश् षोडश कूपात् जलम् आनयन्ति। कन्याश् षोडश कूपात् जलम् आनयन्ति। षोडश कन्याः सन्ति, कूपात् जलम् आनयन्ति। बालिका षोडा विभक्ता। षोडा समूहः इति, षड् समूहः, तस्य कृते षोडा इति वदन्ति संस्कृतेन। पतड्मरुकं सः गृहीतवान्। पतड्डमरुकं सः गृहीतवान्। तड्डोलायमानम् अस्ति। अत्र स्थूलाक्षरैः यानि पदानि लिखितानि सन्ति तत्र सर्वत्र सन्धिः अस्ति, सर्वत्रापि ष्टुत्वसन्धिः अस्ति। यथा बृहत् टीका, बृहत् टीका, बृहत् टीका, तकारस्य स्थाने टकारः जातः। उत्टङ्कनम्, उत्टङ्कनम्, अत्रापि तकारस्य स्थाने टकारः जातः। उड्डयते, उड्डयते, तवर्गस्थ तकारस्य स्थाने अत्र डकारः जातः। धनुष्टङ्कारः, धनुष्टङ्कारः, अत्र सकारस्य स्थाने षकारः जातः। कन्याषोडश, कन्यास् षोडश, अत्र सकारस्य स्थाने षकारः जातः। बालिकाषोढा, बालिकास् षोढा, सकारस्य स्थाने षकारः जातः। पतड्डमरूकं, पतत् डमरूकं, पतत् तवर्गस्य स्थाने तवर्गस्थ तकारस्य स्थाने डकारः जातः। तड्डोलायमानं, तत् डोलायमानं, तवर्गस्थ तकारस्य स्थाने डकारः जातः। एवं अत्र अभ्यासेषु अपि ष्टुत्वसन्धेः सन्दर्भे कतिचन उदाहरणानि दत्तानि सन्ति। यथा प्रथमः अभ्यासः अस्ति, तत्र प्रथमम् उदाहरणम् अस्ति तत् टीका, तत् टीका। यद् आरम्भे तकारः अस्ति तद् स्थाने टकारः भविष्यति। एवमेव अन्येषु उदाहरणेषु वयं स्वयं सन्धिं कृत्वा पश्यामः। पुनः पाठस्य अन्ते यद् उत्तरं दत्तमस्ति ततः वयं मेलयित्वा आत्मनः परीक्षणं कुर्मः, यद् अस्माभिः लिखितम् अथवा अस्माभिः लिखितः सन्धिः अथवा कृतः सन्धिः सम्यक् अस्ति उत न। द्वितीयः अभ्यासः अस्ति, तत्र प्रथमम् उदाहरणम् अस्ति एतत्, एतड्डमरूकम्, एतत् डमरूकम्। अत्र प्रथमे यः तकारः अस्ति तस्य स्थाने डकारः इति परिवर्तनं जातमस्ति। तकारस्य ड इत्यनेन सह योगः अस्ति, अतः तकारस्य स्थाने डकारः जातः अस्ति। सत् टिप्पणी, सत् टिप्पणी, सत् टिप्पणी इति। एवं वयं पूर्ववर्णः कः, तेन सह कस्य वर्णस्य संयोगः जातः, पुनः कस्य वर्णस्य स्थाने किं परिवर्तनं जातम् इति वयम् आत्मनः एतेषु उदाहरणेषु परीक्षणं कर्तुं शक्नुमः।